श्री महालक्ष्मी ललिता कवच सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कोणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कोणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु
प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च प्रकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कोणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च प्रकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा
नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपि पञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान् मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा
भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी
अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मंगलानि सर्वदा सर्वमंगला देहेन्द्रिय मनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोतरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान् मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मंगलानि सर्वदा सर्वमंगला देहेन्द्रिय मनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोतरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत्
सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कोणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोत्तरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडश मां पातु गजारूढा स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपि पञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कोणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा
असत्यात् क्रूरचिन्तातो हिंसातश्चोतरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडशमां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद देवता कुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वाला मालिनी विग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संख्ययात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चोतरस्तथा स्तमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्यः षोडशमां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगः सर्वगः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपपिपञ्चास्य तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातरजपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी